ारायणा अखिल गुरो भगवन्नमस्ते नारायणीयम् दशकम् वेणुकासुरवद अतीत्यबाल्यम् जगदा पदे त्वम् उपेत्यवौ गण्डवयो मनोज्ञम् उपेक्ष्यवल्सावनमुत्सवेन प्रावर्तदा गोगणपालनायाम् क्रमस्यानुगुणैव सेयम् मरुत्पुरा दीश तव प्रवृत्तिः गोत्रा परित्राणक् देवतीर्नख तदेव कथापि रामेण समम् वनान्ते वीक्षचरन् सुहेन श्रीदामनाम्नः स्वसहस्य वाचा मोदादः देनुगाननम् त्वम् उत्तालताली निवहेतु दुःखत्या भलेन दूदेद बलेन दुर्व्याम् मृदुःखरच्छाभ्यपदत्पुरस्ताद् फलोत्करो देनुग समुद्यतो दैनुकपालनेऽहम् कथम् वदम् दैनुकमद्य कुर्वे इदीव मत्वा ध्रुवमग्रजेन सुदौगयोदारमधीगणस्त्वम् तदीयवृत्त्यानभिजम्बुकत्वेन उभागदान् अग्रज संयुतस्त्वम् जम्बूफलानीव तदा निरास्तः तालेषु खेलन् भगवन्निरास्तः विनिग्नदि त्वय्यदजम्बुकौहम् स नामकत्वादुरुणस्तदानीम् भयाकुलो जम्बुग नाम देयम् सुधि प्रसिद्धम् तवावतार्यस्य फलम् मुरारे सञ्चादमद्येदि सुरैनुदस्त्वम् सत्यम् फलम् चादनिहेदिहासि बालैः समम् तालफलान्यबुङ्क्ताः मधुद्रुवशृन्दि बृहन्दितानि फलानि मेदो भरबृन्दि भुक्त्वा तृप्तैश्च तृप्तैर्भवनम् फलौहम् महद्विरागाः घलु बालकैस्त्वम् हदो हदो देनुग इत्युपेत्य फलान्यदद्भिर्मधुराणि लोकैः जयेदि जीवेदि नुदो बोत्वं त्वम् मरुत्पुरादीश्वर पाहि रोगाद् सर्वत्र गोविन्द नाम गोविन्दा गोविन्दा नारायण अखिल गुरो भगवन्नमस्ते हरे कृष्णा വായിരപ്പ നാരായണ നാരായണ നാരായണ